नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि उदं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति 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 शीर्षाम्याख्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशीर्षाध्यायः सखनौ यशः सखनौ ब्रह्मवत्ससम् अनादस्सगुंहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मं तावदगुंहिता इत्यासक्ष्यते अदादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यदिलोकम् अदादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आवसन्धिः वैद्युतसन्धानम् इत्यदिज्योतिषम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्देवासुत्तररूपम् विद्यासन्धिः प्रवचनकं सन्धानम् इत्यदिविद्यम् अदादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकं सन्धानम् इत्यदिप्रजम् अदाध्यात्मम् अदरागणपूर्वरूपम् उत्तरागणोत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामभासगुंहिताः य एवमेधामभासगुंहित व्याख्यातामेन सन्धीयते प्रजया वसुभिः ब्रह्मवक्षसेन अन्नाद्येन सुवर्घ्येन लोकेन यः सन्तसा वृषभो विश्वरूपः छन्दोभ्यो समृतात् सम्बभूव समेन्द्रो वेदया शृणोतु अमुदस्य देवधारणो भूयासम् शरीरं मे विसर्जनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मण कोशोऽसि वेदया विहितः धर्मे भोपाय आवहन्ति विदन्भान कुर्वाणासीरमात्मनः वासागुंसि मम कावस्य अन्नपाने स सर्वदा ततो मे श्रियमावह लोमसाम्बसिभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोधनेशानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा तन्वावह प्रविशानि स्वाहा समावह प्रविश स्वाहा तस्मिन् सहस्रसागे निपगागं द्वयवृजे स्वाहा यदा भद्रवदयायन्ति यदा मासा अगर्जरन् एवं मां ब्रह्मचारिणः तादरायन्ति सर्वदा स्वाहा प्रतिवेशोऽसि प्रमाभागि प्रमाभज्यत्वात् भूर्भुवत्सुवरिदिवायेनास्तिस्रो व्याहृतयः आसामुखस्मैतान् चतुर्थीं माघासमस्य प्रवेदयते मगैरे तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुवैद्यन्तरिक्षं सुवरिद्यसो लोकः मग इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरिद्यादित्यः मग इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिषं महीयन्ते भूरिति वा वृषः भुव इति सामानि सुवरिति यजो गुंसि मग
ब्रह्मणावाव सर्वे वेदामगीयन्ते पूरिति वै प्राणः भुव इत्यभानः सुवरिति व्यानः मघ इत्यन्नम् अन्नेन वाव सर्वे प्राणामगीयन्ते तावायेना सदस्तक्षदुत्ता सदस्तक्षदश्लोक्यावृतयः आयो वेद सवेद ब्रह्म सर्वे स्मै देवा बलिमा वहन्ति तय एषो अन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण चारुके तैषस्तन इव फलं पथे शेषयोनिः यत्रासुके शान्तो विवर्तते यावोके शीर्षकभागे भूरित्यग्नौ प्रतिष्ठते भुव इति वायौ सुवरित्यादित्ये मघ इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पदे वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मज्ञानारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं ज्योतिषोऽन्तरदिशाः अग्निराहुरादित्यचन्द्रमा नक्षत्राणि आपघोषतयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं प्राणो व्यानो बाण उदानः समानः चक्षुश्रोत्रं मनोवाक् तत्सर्वमाहुं सद्गुस्नावासि भज्या एतदधि विदाय ऋषिरो भूतते कान्तं वा इदगुं सर्वम् कान्तेनैव मां सद्गुस्पृणोतीति ओमिति ब्रह्म ओमिति इदगुं सर्वम् ओमित्येतदनुगृह्यस्मवाप्यो श्रावयेद्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सपुंसन्ति ओमित्यध्वर्युर्प्रतिगिरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नुवानीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने सत्यं च स्वाध्याय प्रवचने तपस्य स्वाध्याय प्रवचने तमश्च स्वाध्याय प्रवचने तमश्च स्वाध्याय प्रवचने अग्निश्च स्वाध्याय प्रवचने अग्निहोत्रं च स्वाध्याय प्रवचने अविदयश्च स्वाध्याय प्रवचने मानुषं च स्वाध्याय प्रवचने प्रजाश्च स्वाध्याय प्रवचने प्रजरश्च स्वाध्याय प्रवचने प्रजाविश्च स्वाध्याय प्रवचने सत्यमिति सत्यवसारावीतरः तपैति तपो नित्यपौरुषिष्टिः स्वाध्याय प्रवचने वेदिनागो मौद्गल्यः तद्दिदवस्तद्दिदवः अकं दृश्यचरेरिव कीर्तिभृष्टं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वतमस्मि द्रविणपुंसवत्ससं सुमेधा अमृतोक्षितः इति संगोर्वेदानुवचनं वेदमनुचाचार्यं देवासिनमनुशास्ते सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियन्द्रन्माहृत्य प्रजादन्तं मागहस्येत्सिः सत्यान्न प्रमदिधव्यं धर्मान्न प्रमदिधव्यं कुशलान्न प्रमदिधव्यं पूज्यैन प्रमदिधव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदिधव्यं देवपितृकार्याभ्यान्न प्रमदिधव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्सदेशः देश उपदेशः एषा वेदो वंशविर् एतदनुशासनम् एवमुवासितव्यम् एवमुवैतद्भाष्यम् तन्नो मित्रशम्भरुणः तन्नो भवत्मध्यमः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः
नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवादिशं ऋतमवादिशं सत्यमवादिशं तन्मावीर तद्वक्तारमावीर आभीम आवीर वक्तारम् ओम शांति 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 सकना भवतु सकनौ भुनक्तु सकवीर्यं करवावहै तेजस्विनावती नमस्तु भाविद्विषावहै ओम शांति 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 ब्रह्मविदाप्नोति परां तरेषायुक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमेव्योमन्य सोऽप्नुते सर्वान् कामान् सः ब्रह्मणा विवक्षिते तस्मात् वा येनस्मादात्मन आकाशसम्मूलः आकाशात् वायोरग्निः अग्नेरावः अद्य पृथिव्यै पृथिव्या ओषधयः ओषधीभ्योऽन्नाम् अन्नात् पुरुषः तवायेष पुरुषोन्नरसमयः तस्य यजमेवशिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजायन्ते याकाश्य पृथिवीयुस्सुताः अतो अन्नेनैव जीवन्ति अदैनमयन्तः अन्नभुङ्गिभूतानां ज्येष्ठः तस्मात् सर्वोत्तममुच्यते सर्वं वैरेन्नमाप्नुवन्ति ये अनं ब्रह्मो वासते अन्नभुङ्गिभूतानां ज्येष्ठः तस्मात् सर्वोत्तममुच्यते अन्नात् भूतानि जायन्ते जातान्यन्येन वर्तन्ते अद्यदेत्वितभूतानि तस्मादन्नं तदुच्यते इति तस्मात् वा एतस्मादन्नसमयात् अन्योऽन्त्रात्मा प्राणमयः येनैष पूर्णः तवा एष पुरुषविद एव तस्य पुरुषविदधा अन्वयं पुरुषविदः तस्य प्राण एव शिरः यानो दक्षिणपक्षः अपानो उत्तरपक्षः आकाश आत्मा पृथिवीमुच्चं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवच्चये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते अन्नगुहि भूतानां ज्येष्ठः तस्मात् सर्वायुषमुच्यते तस्यैव शरीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् प्राणमयात् अन्योऽन्तरात्मा मनोमयः तेनैष पूर्णः तवा एष पुरुषविदः दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अदर्वाङ्गिरसपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न विवेदि कथासर्वेदि तस्यैव शारीर आत्मा यः पूर्वस्य तस्यात्मा एतस्मात् मनोमयात् अन्योऽन्तरात्मा विज्ञानमयः तेनैष पूर्णः तवा एष पुरुषविद एव तस्य पुरुषविदधाम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः उदं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा मघमुच्चं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि सः विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्मचेद्वेद तस्मान् चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समस्तुते इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् विज्ञानमयात् अन्योऽन्त्र आत्मा मूलमयः तेनैष पूर्णः तवा एष पुरुषविद एव तस्य पुरुषविदधाम् अन्वयं पुरुषविदः तस्य शिरः भूतो दक्षिणपक्षः
अमोद उत्तरपक्षः आनंद आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव भवति असद्ब्रह्मेति वेदसे अस्ति ब्रह्मेति चेद्वेद सन्दमेनं ततो विदुर्ति तस्यैव शारीर आत्मा यः पूर्वस्य अनोदोऽनुप्रश्नः उदा विद्वानमुं लोकं प्रेत्य गच्छ न गच्छति आवो विद्वानमुं लोकं प्रेत्य गच्छि समस्मृता सो कामयदः प्रभुत्यां प्रजायेति सततोऽप्यधः सदवर्तत्वा इदं सर्वमसुतः नदिकण्डिञ्च तद्दृष्ट्वा तदेवानुप्राविशते तदनुप्रविश्य तच्चदेत्सावति निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विञ्जानञ्च विञ्जदिदञ्च तत्सत्या नित्या सक्षते तदप्येष श्लोको भवति असत्त्वा इदमग्र आसीत् ततो वै सजायत तदत्मानस्वयमुद्र तस्मात् तत्सुकृतमुच्चरैः यद्वैतत्सुकृतं रसो वै सः रसगुह्ये वायं लक्ष्मानन्दी भवति गोह्ये वाण्याद्यप्राण्याद् यदेष आकाशानन्दो न स्यात् एष एवानन्दशाली यदाप्येवैषयेतसिंहदर्शयामेर्तेन वयं प्रतिष्ठामिन्दते अतसो वयं गतो भवति यदाप्येवैषयेतस्मिन् सर्वमन्तरं गुरुते अतस्य वयं भवति तत्तेयमयं दिदिशो मन्वारस्य तदप्येष श्लोको भवति भीषाण्यात्माला भवते भीषोदेति सूर्यः भीषात्माग्निचेन्द्रञ्च मृत्युर्नावति पञ्चमैः चैषानन्दयज्ञापुंसा भवति युवा स्यात् सात् युवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः तत्येयं पृथिवी सर्वा विद्यते पूर्णा स्यात् तयो मानुष आनन्दः ये मानुष आनन्दाः सवयेको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियत्तथा कामगतस्य ये सदं मनुष्यगन्धर्वाणामानन्दः सवयेको देवगन्धर्वाणामानन्दः श्रोत्रियत्तथा कामगतस्य ते ये सदं देवगन्धर्वाणामानन्दः सकयेकपितॄणाञ्चिरलोकलोकानानन्दः श्रोत्रियत्तथा कामगतस्य ते ये सदं पितॄणाञ्चिरलोकलोकानानन्दः सकयेकाचारजानां देवानामानन्दः श्रोत्रियत्तथा कामगतस्य ते ये सदं आचारजानां देवानामानन्दः सकयेककर्मदेवानां देवानामानन्दः देवानप्यग्नि श्रोत्रियत्तथा कामगतस्य ते ये सदं कर्मदेवानां देवानामानन्दः सकयेको देवानामानन्दः श्रोत्रियत्तथा कामगतस्य ते ये सदं देवानामानन्दः सकयेको इन्द्रियसानन्दः श्रोत्रियत्तथा कामगतस्य ते ये